वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी। पद्मालङ्कृत पाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल मंगा, पद्मनाभ प्रिया अलमेल मंगा, पद्मोद्भवा पाहि अलमेल मंगा, पद्मालया पाहि अलमेल मंगा। अलमेल मंगा अलमेल मंगा पाहि हरिप्रिये अलमेल मंगा, अलमेल मंगा अलमेल मंगा पाहि मां पाहि। नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। यशद्वक्ताक्षपारिसज्जापरिष्ठितं विघ्नं निघ्नं च ददतं विश्वक्षीणं समाक्षये। गोविंद गोविंद गोविंद। अद्य श्री भगवतो महापुरुषस्य अद्य ब्रह्मणा विजय प्राप्ति श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः अश्विन्नवर्तमाने व्यवहारके चान्द्रमानेन प्रभवादि सत्य संवत्सराणां मध्ये श्री विश्वावसु नाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे कृष्णपक्षे अष्टम्यायां वासनः वासनस्तु वासनः वासनस्तु इन्दुवासनस्थायां शुभनक्षत्र उत्तराषाढा नक्षत्रयुक्तायां शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ श्री भगवताज्ञाया भगवत्कैङ्कर्य रूपं श्रीमन्नारायण प्रीत्यर्थं श्री भोग श्रीनिवास समेत श्री पद्मावती दिव्य श्री चरणारविन्दयोः राजराष्ट्र अभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं सर्वेषां महाजनानां क्षेमस्थैर्यवीर्यविजयायुरारोग्य अष्ट ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकामोक्षचतुर्विलफलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थम् मनोवाञ्छताफलपूर्णफलसिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूलसिद्ध्यर्थं श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं श्रीपद्मावती दिव्यश्रीचरणारविन्दयोः प्रातःकाल कल्याणोत्सवाङ्ग आचार्य मुखेन कारयिष्ये। Thank you. శుభాన్ని అందించేటువంటి చక్కని శ్రీ విశ్వావసునామ సంవత్సరం, ఉత్తరాయణం, వసంత ఋతువు, చైత్రమాసం, కృష్ణపక్షంలో అష్టమి తిథి పూర్వకంగా సాగుతూ ఉండేటువంటి చక్కని సోమవారం నాడు అదిగో శుభోదయంగా అమ్మవారు తమ యొక్క నిత్య సేవా విశేషాలను అందుకున్నటువంటి వారై చక్కగా రెండవ యామంలో అద్భుతమైనటువంటి రీతితో తమ యొక్క నిత్య తిరు కళ్యాణోత్సవ విశేషాన్ని సాక్షాత్తు దేవనాయకుడైనటువంటి ఆ గోవిందుని యొక్క హస్తపద్మాన్ని అందుకునేటువంటి శుభకరమైనటువంటి తిరుకళ్యాణ విశేషాన్ని నిర్వహించుకుంటూ ఉన్నటువంటి శుభక్షణాలు. సౌందర్యోద్వేల హేమాంబుజమహిత మహాపుష్యన్నీలారవింద ప్రతిమవర కృపాపూర సంపూర్ణ నేత్రా జ్యోత్స్నా పీయూషధారావహన వసుషమ వందే సిద్ధేశ చేతః సరసిజ నిలయాం చక్రి సౌభాగ్యవృద్ధిం. అమ్మవారి యొక్క అందమైనటువంటి కంఠంలో మెరిసేటువంటి నవరత్నమాలా విశేష కాంతులతో ప్రతిభావంతమైనటువంటి చక్కని సౌందర్య రాశిగా నవవధువుగా అమ్మవారు సౌందర్య ఉద్వేల హేమాంబుజ మహిత మహాస్వరూపం అమ్మవారిది. శ్రేష్టమైనటువంటి శృంగార సముద్రం సౌందర్య సముద్రంలో ఉద్భవించినటువంటి బంగారు పద్మంలో ఆవిర్భవించినటువంటి మహాస్వరూపం, చక్కగా వికసించినటువంటి నీలాంబుజం, నల్ల కలువలాగా వికసించినటువంటి శ్రేష్టమైన స్వరూపంతో ప్రకాశించే అయ్యవారు ఆయన యొక్క అందమైనటువంటి కన్నుల నుంచి జాలువారేటువంటి ఆ కరుణారసమే అమ్మవారి స్వరూపం అంటారు. అటువంటి శ్రేష్టమైనటువంటి కరుణ అనేటువంటి ఆయనలో ఉన్నటువంటి కరుణారసమే అద్భుతమైన అమ్మవారుగా ఆయన హృదయం నుంచి మంత్రస్వరూపంగా మంత్రరూపిణిగా ఆవిర్భవించినటువంటిదై కరుణాపూరితమైనటువంటి చూపులతో విశ్వాన్ని దర్శిస్తూ స్వామివారి యొక్క సహజ సిద్ధమైనటువంటి స్వరూపం ఏదైతే అమృత స్వరూపం, సమస్తమైనటువంటి దుఃఖాలు, మరణాలు, జనన మరణాలతో కూడిన సమస్తాన్ని కూడా కరిగించి దూరం చేసేటువంటి ఆ దివ్య రూపం. దేవసవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పుణేమహే వైశ్వదేవే పునదే దేవ్యాగాత్ యస్యై బహ్వే స్తన్వో వేద పృష్ఠాహతయామదంతస్తమాద్యేషు అయజ్ఞస్యామపతయోరయేణాం వైశ్వానరో రశ్మిభర్మా పునాత్ పాదప్రాణేన శిరోమయో భూద్యావా పృథివీ పయసాపయోభిర్దావరే యజ్ఞయే మా పునేతాం బృహద్భ్యः సవితస్త్రిభిः వరశిష్టైర్దేవమన్మభే అగ్నే దక్షైः పునాహిమా येन దేవా అపునత येनापो దివ్యంగశ తేన దివ్యేన బ్రహ్మణా ఇదం బ్రహ్మ పునేమహే యః పావమానే రధ్యేతి ఋషిభిः సంభృతగుం రసం సర్వగుం సభూతమస్నాతి స్వదితం మాతరిష్వనా పావమానేర్యో అధ్యేతి ఋషిభిः సంభృతగుం రసం తస్మై సరస్వతే దుహే క్షీరగుం సర్ప్యర్మదోదకం పావమానే స్వస్తయనే సుదుఘాహి పయస్వతి ఋషిభిः సంభృతో రసः బ్రాహ్మణేషు మృదుగం హితం పావమానేర్దిశంతు నః ఇమం లోకమథో అమం కామాన్ సమర్దయంతు నః దేవైర్దేవైः సమాభృతాः పావమానే స్వస్తయనే సుదుఘాహి ఘృతస్తుతः ఋషిభిः సంభృతో రసः బ్రాహ్మణేషు మృదుగం హితం येन దేవాः పవిత్రేణ ఆత్మానం వణదే సదా తేన సహస్రధారేణ పావమాన్య పునంతు మా ప్రాజాపత్యం పవిత్రం శతోద్యామగుం హిరణ్మయం తేన బ్రహ్మవిదో భయం పూతం బ్రహ్మ పుణేమహే ఇంద్రసునీతే సహ మా పునాతో సోమస్వస్త్యా వరుణः సమేచ్య. యమో రాజా ప్రవృణాభిః పునాతు మా జాతవేదా మూర్జయంత్యా పునాతు భూర్భువः తच्छంయోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దేవే స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం జగాతు భేషజం షణ్ణో అస్త్వద్విపదే శం చతుష్పదే. ఓం శాంతి శాంతి శాంతి. పూర్వా జాతా దేవేభ్యస్త్రయుగం పురా మనైన బభ్రూణా మహగ్గ శతం ధామాని సప్త చ శతం వో అంబధామాని సహస్రముతవోరుహ శతక్రత్వో యూయమిమం మే అగదం కృతాం ఓషధే ప్రతే గృభ్ణేత పుష్పావతే ప్రసోవరేః అశ్వా ఇవ సజిత్వారేర్వేరుధపారయిష్ణవా ఓషధిర్తే మాతరస్తద్వో దేవేరుపబ్రువే సనేయమశ్వంగాం వాస ఆత్మానందవ పురుషా అశ్వత్థేవో నిషదానం పర్ణేవో వసతిష్కృతా గోభాజ ఇత్కిలాసధయత్సనవధపౌరుషం యత్రౌషధే సమగ్మాతరాజానः సమేతా ఇవ విప్రస ఉచ్యతే భృషగ్రక్షోహామేవ చాతనः అశ్వావతే సోమావతే మోర్జయంతే ముదోజసం ఆవిత్స సర్వా ఓషధీరష్మారిష్టదాదయ ఉచ్ఛుష్మా ఓషధీనాం గవో గోష్ఠ దేవేరతే ధనజ్ఞసనిష్యంతే నామాత్మానందవ పురుషా నిష్కృతిర్నామ వో మాతథో యో యజ్ఞస్థనిష్కృతే క్షీరాः పాతతృణే స్తనయదామయతి నిష్కృతా అతివిశ్వాः పరిష్ఠాస్తేన ఏవ వ్రజమక్రమः ఓషధే ప్రాచుచ్యవోర్యత్కించ తన్వోరపాः యది మామాజయన్నహమోషధేర్హస్త ఆదధే ఆత్మాయక్ష్మస్య నశ్యతి పురాజేవ గృభో యథా యస్యౌషధే ప్రసర్పధాంగమంగం పరస్పరః తతో యక్ష్మం విబాదధ్వ ఉగ్రో మధ్యమశేరేవ సాకం యక్ష్మ ప్రపాదచాషేణ కికిదేవినా సాకం వాతస్య ధ్రాజ్యా సాకర్ణస్య నిహాకయా అన్యావో అన్యామవత్వన్యాన్యస్య ఉపావతా తాः సర్వాः సంవిధానానుప్రతి యాः ఫలినేర్యా ఫలా పుష్పాయాశ్చ పుష్పిణేः బృహస్పతి ప్రసూతాస్తానో ముంచన్త్వగ్నః ముంచంతో మాసపథ్యాదతో వరుణ్యాద్యుతాం అథో యమస్య పడ్వేషాత్ సర్వస్మాత్ దేవగల్బిషాత్ అవయతే సమవదంత దివ ఓషధయస్పరే. यञ्जीवमश्नवामहै न सरिष्याधिपुरुषः या ओषधेः पूर्वा आजाता या ओषधेः सोमराज्ञैर्बह्वे सतवे चक्षणाः तासामसि त्वमुत्तमारङ्कामाय सग्नहृदे या ओषधे सोमराज्ञैर्विष्ठिता पृथिवी मना बृहस्पति प्रसूता अस्यै संदत्तवीर्यम् याश्चेदमोपशृण्वन्ति याश्च दूरं परागताः सर्वाः सङ्गत्य विरदोऽस्यै संदत्तवीर्यम् नाशयित्रे बलासस्यार्षस उपचितामसे अथोषतस्य यक्ष्माणां पाकारोरसे नाशने मावोरिषत्खनिता यस्मै चाह खणामिवः द्विपच्च दुष्पदस्माकज्ञ सर्वमस्त्वनातुरम् ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै कृणोति ब्राह्मण तज्ञराजन्वारयामसे त्वां गन्धर्वागणज्ञस्त्वामिन्द्रस्त्वां बृहस्पतेः त्वामोषधे सोमो राजा विद्वान् यक्ष्माद मुच्यताम् त्वमुत्तमास्योषधे तव वृक्षा उपस्तयः उपस्तिरस्तु सोऽस्माकं यो अस्मा अभिदासति मामाहिज्ञासे जनिताय पृथिव्या यो वादिवज्ञ सत्यधर्मा व्यानाट तश्चापश्चन्द्रा प्राथमो जजानकस्मै देवाय हविषा विधेमा अभ्यावर्तस्व पृथिवी यज्ञेन पयसा सह पपान्ते अग्निर्षितो आरोहत् अग्नयत्ते शुक्रं यच्चन्द्रं यत्पोतं यच्च यज्ञियम् तद्देवेभ्यो भरामसे ईशमोर्जमहमित आदमृतस्य योनिं महिषस्य धाराम् आमाघोषं विषत्वातनोषु जहामि सुधिमने राममेवाम् अग्ने तव श्रवो वयो महिं भ्राजन्ते अर्चयो विभावसो बृहद्भानो शवसा वाजमुग्ध्यं ददासि दासुषे कवे पावकवर्चा शुक्रवर्चा अनोनवर्चा उदयर्षि भानुनाः पुत्रो मातरा विचरण्यपावसि प्रणक्षि रोदसे उभे ऊर्जो नपाज्जातवेदश्वशस्त्यभर्मन्दस्व धीतिभर्हितः ते इषः सन्दधुर्भुरे वर्पसश्चित्रोदयो वामजाताः रज्जन्नग्न प्रथयस्व जन्तुभिरश्मेरायो अमर्त्या सदर्शतस्य वपोषो विराजसे प्रणक्षे सानसङ्क्रतुम् यष्कर्तारामध्वरस्य प्रचेतसङ्क्षयन्तज्ञ राधसोमः रातिं रामस्य सुभगां महिमिषं दधासि सानसज्ञरयम्। ऋतावाहनं महिषं विश्वदर्शतमग्निज्ञ सुम्नाय दधिर पुरोजनाः शुत्कर्णज्ञ सप्रथस्तमन्त्वा गिरादेव्यं मानुषायुगा आप्यायस्व समे दुध विश्वतः स्वामवृष्ण्यम् भवावाजस्य सङ्गथे सन्तपयाज्ञास्य समायन्तु वाजा संवृष्ण्यान्यभिमातिषाः आप्यायमानो अमृताय सोमदिविश्रवाग् सुत्तमाने धिष्वा आप्यायष्वमदिन्तमसोमविश्वेभिरज्ञ सुभिः भवान सप्रथस्तमः सखा वृधे आते वत्स्वामनायमत्परवाचत्सधस्थात् अग्ने त्वाङ्गामया गिरां त्वभ्यन्ता अङ्गिरस्तमविश्वास्वक्षतयः पृथक् अग्ने कामाय यमिरे अग्निः प्रियेषु धामासु कामो भूतस्य भव्यस्य सम्रालेको विराजति। मये गृह्णाम्यग्रे अग्निज्ञराजस्पोषाय सुप्रजास्त्वाय सुवीर्याय मामो देवताः सजन्ताम् अपां पृष्ठमासि योनेरग्न्याः समुद्रमभित पिन्वमानम् वर्धमानो महा आज पुष्कर दिवो मात्रया वरिम्णा प्राधस्वा ब्रह्मा जज्ञानं प्रथमं पुरस्तात् विषेमत सुरुजो वेद आवह स बुध्न्या उपमा अस्य विष्ठा सतश्च योनिमसादश्च विवाह हिरण्यगर्भः समावर्तताग्रे भूतस्य जातः पतिरेका आसीत् सुधाधार पृथिवीं मुदे मां कस्मै देवाय हविषा विधेम द्राप्सश्च स्कन्द पृथिवे मनोद्यामिमं च योनिमनुयस्य पूर्वाः समानयोनिमनो सञ्चरन्दं द्रप्सञ्जोः म्यनो सप्तहोत्राः। नमोऽस्तु सर्पेभ्यो ये च पृथिवी मनो ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः। या इषावो यातु दानानां ये वा वनस्पते ज्ञाना ये वा वटेषु शरदे तेभ्यः सर्पेभ्यो नमः। ये वा विरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदास्कृतं तेभ्यः सर्पेभ्यो नमः। क्रोडोष्वपाज प्रसेदन्न पृथ्वी याहिराजे वामवां इभेनाम् त्रिष्वे मनः प्रसेदिन्द्रो नाडोस्तासि विद्या रक्ष सस्थपिष्ठैः तव भ्रमासाशियापदन्त्यनुस्पृश दृशता शोषो जानः। तपोगश्यग्ने जुह्वापतङ्गानसंविष्पागुल्कोः प्रतिष्पशो विसृजतोर्णेतमो भवापायुर्विशो अस्या अदब्धः यो नो दूरे अघषग्गसो यो अन्त्यग्ने माकष्टे यथिरादधर्षेत् उदग्नादिष्ठ प्रत्यातानुष्वन्यमित्रा ओषधात्तिग्महेते यो नो अरादिग्समिधानचक्रे नीचादन्ध्यक्षतस न शुष्कम् ऊर्ध्वो भव प्रतिविद्याद्यस्मदाविष्कृणुष्व देव्यान्यग्ने अवस्थिरादनु हि यातु जूनाञ्जामिमजामिं प्रमृणेह शत्रून् अग्नेष्त्वा तेजसा साधयामि अग्निर्मूर्धादिवत्ककुत्पतिः पृथिव्या अयम् अपाग्यरेताग्यसि जिन्वति इन्द्रस्य त्वौजसा साधयामि भुवो यज्ञस्य रजसश्च नेता यत्र नियुध्य स च शिवाभिः दिव्यमूर्धानं दधिषे स्पर्श जिह्वामग्ने चकृषे हव्यवाहम् ध्रुवासे धरुणास्त्रता विश्वकर्मणा मा त्वा समुद्र उद्वदीन् मासोपर्णो व्यधमाना पृथिवेन्द्रग्रः प्रजापतिष्ट्वा साधयत्वपां पृष्ठे समुद्रस्य मन् यजस्वतीं प्रथस्वतीं प्रथस्व पृथिव्यसे भोरसि भूमेरस्य देतिरसि विश्वधाया विश्वस्य भुवनस्य धर्त्रे पृथिवी यच्छ पृथिवेन्द्रग्रः पृथिवीं माहिज्ञसेः विश्वस्मै प्राणाया पानायो व्यानायो दानाय प्रतिष्ठायै चरित्राय अग्निष्ट्वाभिपादु मह्या स्वस्या सर्देशा सन्तमेन दया देवदयाङ्गिरस्मध्रुवासेद्वा काण्डात् काण्डात् परोहं दे परोष परुषस्परे एवानो दोर्वे प्रदानो सहस्रेण सतेन च या शतेन प्रधनोषे सहस्रेण विरोहसे तस्यास्ते देवेष्टके विधेम हविषा वयम् यास्ते अग्ने सूर्ये रुचो दिवामातन्वन्ते रश्मिभिः ताभर्णो अद्य सर्वाभिरुचे जनाय नस्कृधि यावो देवाः सूर्ये रुचो गोष्वश्वेषु या रुचाः इन्द्राग्नेताभ्यः सर्वाभिरुचन्न धत्त बृहस्पते विराट् ज्योतिरधारयत् स्वराट् ज्योतिरधारयत् प्रजापतिष्ट्वा साधयतु पृष्ठे पृथिव्या ज्योतिष्मते विश्वस्मै प्राणाया पानाय व्यानाय विश्वं ज्योतिर्यच्छा अग्निष्टेऽधिपतिस्तया देवतायाङ्गिरस्व। ध्रुवासेदा। मधुश्च माधवश्च वासन्तिका ऋतो अज्ञरन्दश्लेषासे कल्पेदान्या वा पृथिवे कल्पं दामाप ओषधय कल्पं दामग्नयः पृथङ् मम ज्येष्ठ्याय सौरदाः। ये अग्नयः समानसोऽन्तरा द्यावा पृथिवे इमे वासन्तिकारतो अभिकल्पमाना इन्द्रमिव देवा अभिसंवेशन्तु तया देवतयाङ्गिरस्व ध्रुवेशे दत्तम्। अशाह्लासि सह माना सहस्वराते सहस्ववृतनायतः सहस्रवीर्यासि सामा जिन्वा सहस्वेमा अभिमाते सहस्ववृतनायतः सहस्व सर्वं पाप्मानग् सह मानास्योषधे। मधुवातारदायते मधुक्षरन्ति सिन्धवः मात्वेर्न सन्तोषधीः मधुनक्तामुतोषसो मधुमत्पार्थिवग्रजाः मधुद्यौरस्तु नः पिता मधो मां नो वनस्पतिर्मधो मां अस्तु सूर्यः मातृर्गावो भवन्तु नः। अपाङ्गं भंसेदमात्वा सूर्योऽभिताप्सेन् माग्निर्वैश्वानरः। अच्छिन्नपत्रा प्रजा अनुवेक्षस्वानुत्वा दिव्यावृष्टिः सचताम्। त्रेन् सामुद्रान् सामृगसुपानवत् मधुवातारुदायते मधुक्षरन्ति सिन्धवः माद्वेर्नः सन्तोषधीः मधुनक्तमुतोषसो मधुमत्पार्थिवग्रजाः मधुद्यौरस्तु नः पिता मधो मां नो वनस्पतिर्मधो मां अस्तु सूर्यः माद्वेर्गावो भवन्तु नः। अपाङ्गं भंसेदमात्वा सूर्योऽभिताप्सेन् माग्निर्वैश्वानरः। अच्छिन्नपत्रा प्रजा अनुवेक्षस्वानुत्वा दिव्या वृष्टिः सचताम्। त्रेन् समुद्रान् समासृपत् स्वर्गानपां पदर्वृषभ इष्टकानाम् पुरेशं वसानः स्वकृतस्य लोके तत्र गच्छ यत्र पूर्वे परेतः। महेद्योः पृथिवी च न इमं यज्ञं मिमिक्षताम् पिप्रतान्न भरेमभिः। विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा। तद्विष्णोः परमं पदज्ञ सदा पश्यन्ति सूरयः दिवेव चक्षुराततम्। विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा। ध्रुवासि धरुणेतो जज्ञे प्रथममेभ्यो योनिभ्यो अधिजातवेदाः। सगायत्र्या तृष्टुभा अनुष्टुभा च देवेभ्यो हव्यं वाहत प्रजानन्। इषे राये रामस्वसहसे द्युम्न ऊर्जे अपत्याय सम्रालसि स्वरालसि सारस्वतोत्तोत्सौ प्रावताम् अग्ने युक्ष्वाहि एतवाश्वासो अस्य देवसत्सभा परं वहन्त्य मन्यवे युक्ष्वाहि देवहोता मां अश्वां अग्ने रथिरेव निहोता पूर्व्यः सदः। सम्यक् स्रावन्दे सरितो न धेना अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अभिचागशीमि हिरण्ययो वेतसो मध्ये अग्नेः ऋचे त्वा आरुचे त्वा आभासे त्वा ज्योतिषे त्वा अभोदितं विश्वस्य भुवनस्य वाजिनमग्निर्वैश्वानरस्य च अग्निर्ज्योतिषा ज्योतिष्मान् रुक्मा वर्चसा वर्चस्वान् सहस्रदा असि सहस्रायत्वा आदित्यं गर्भं पयसा समं सहस्रस्य प्रतिमां विश्वरूपम् परिवृन्धि हरसामाभिमग्नस्था शतायोषं गृणहि चीयमानः वातस्य ज्योतिं वरुणस्य नाभिमश्वं जज्ञानज्ञशरीरस्य मध्ये शिशं नदीनाग्हरिमद्रिबुद्धमग्ने माहिज्ञसे परमे व्योमन् अजस्रमिन्दो मरुशम्भुरन्युमग्निमीले पूर्वचित्तिर्नमोभिः सपर्वभर्वतुषः गां माहिज्ञसे तदितिं विराजम् वरोत्रें त्वष्टुर्वरुणस्य नाभिमविञ्जज्ञानाग् रजसः परस्मात् महिज्ञसाहस्रेमसोरस्य मायामग्ने माहिज्ञसे परमे व्योमन् यो अग्निरग्निरध्यजायत शोकात् पृथिव्या उत वा दिवस्परे येन प्रजा विश्वकर्मा जजानतमग्नेहेल परे देवृणक्तु चित्रं देवानामुदगादने कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षज्ञसूर्य आत्मा जगतस्तस्तुषश्च इमं माहिज्ञसेर्द्विपादं पशुज्ञसहस्राक्षमेधाय चीयमानः मयं पशुं मेधमग्ने जुषस्वतेन जिन्वानस्तन्वो निषेद मयं ते सुगृच्छतु यं विष्मस्तं ते सुगृच्छतु इममोर्नायं वरुणस्य नाभिन्द्वजं पशूनां द्विपदां चतुष्पदाम् इमं माहिज्ञेषिरेघशपं पशुं कानिक्रदं वाजिनं वाजिनेषु गौरमारण्यमनो ते दिशामि तेन जिन्वानस्तन्वो निषेद गौरं ते सुगृच्छतु यं विष्मस्तं ते सुगृच्छतु इमज्ञसाहस्रज्ञशतधारमुत्सं व्यच्यमानज्ञशरीरस्य मध्ये घृतं दुहानामदितिञ्जनायाग्ने माहिज्ञसे। परमे व्योमन् गवयमारण्यमनो दिशामि तेन जिन्वानस्तन्वो निषीद गवयन्ते सुगृच्छतु यन्विष्मस्तन्ते सुगृच्छतु इममोर्णायं वरुणस्य नाभिं पशूनां द्विपद चतुष्पदः त्वष्टप्रजानां प्रथमं जनेत्रमग्ने माहिज्ञासे परमे व्योमन् उष्ट्रामारण्यमनो दिशामि तेन जिन्वानस्तन्वो निषीद उष्ट्रं ते सुगृच्छतु यं विष्मस्तं ते सुगृच्छतु अजो ह्यज्ञरजनिष्ठशोकात् स्व अपश्यज्जनितारमग्रे तेन देवा देवतामग्रमायज्ञस्तेन रोहमाय नोपमे ध्यासः शरभमारण्यमनो दिशामि तेन जिन्वानस्तन्वो निषेद शरभं ते सुगृच्छतु यं विष्मस्तं ते सुगृच्छतु त्वय्यविष्टदासु षोण्ड्रग्नः पाहि शृणुधि गिराः रक्षातोकमुदत्मना अपान्ते मन्सादयाम्यपां त्वद्मन्सादयाम्यपां त्वा भस्मन् सादयामि अपां त्वा ज्योतिषि सादयाम्यपां त्वायन सादयामि अर्णवे त्वा सदने सादयामि समुद्रे त्वा सदने सादयामि सररे त्वा सदने सादयामि अपां त्वा क्षये सादयाम्यपां त्वा सधीषि सादयामि अपां त्वा सदने सादयाम्यपां त्वा सदस्थे सादयाम्यपां त्वा योनौ सादयामि अपां त्वा पुरेश सादयाम्यपां त्वा पाथसि सादयामि गायत्रेण त्वा छन्दसा सादयामि त्रैष्टोभेण त्वा छन्दसा सादयामि जागतेन त्वा छन्दसा सादयामि आनष्टुभेन त्वा छन्दसा सादयामि पाङ्क्तेन त्वा छन्दसा सादयामि। यत्सम्भूतं भूतं चित्राकेतप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानाथमग्रस्तपन्नमितपन्न रोचना रोचमान शोभन शोभमान कल्याणः। सरसिजमुखी सारस नयने। सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सफल मनोरथ साधन शुभदे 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 सरसिजमुखी सारस नयने। हरिवक्षस्थल स्थिर निवासिनी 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 सुरुचिर मंगल सुख स्वरूपिणी हरिवक्षस्थल स्थिर निवासिनी सुरुचिर मंगल सुख स्वरूपिणी सरसिजमुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिजमुखी सारस नयने। भवभयभञ्जनी भक्तजनावनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भुवि परदेवते प्राणो भो वायनो वसन्त प्राणायणः गायत्रे वासन्ते गायत्र्यै गायत्रं गायत्रादुपाग्शरोपाग्श त्रिवृतो रथन्तरम् वसिष्ठर्षि प्रजापतिगृहे तया त्वया प्राणं गृह्णामि प्रजाभ्यः। अयं दक्षिणा विश्वकर्मा तस्य मनो वैश्वकर्मणाम् ग्रीष्मो मानससृष्टुग्रीष्मेः दृष्टुभस्मारज्ञस्मारादन्तर्यामान्तर्यामात् पञ्चदश पञ्चदशात् बृहत् भरद्वाजर्ष प्रजापतिगृहेतया त्वया मनो गृह्णामि प्रजाभ्यः। अयं पश्चात् विश्वव्यचास्तस्य चक्षुर्वैश्वव्यचसम् वर्षाश्चाक्षुष्यो जगति वर्षे जगत्यः मृक्साममृक्सामाच्छुक्रः शुक्रात् सप्तदश सप्तदशात् वैरूपम् जमदग्नर्षि प्रजापतिगृहेतया त्वया चक्षुर्गृह्णामि प्रजाभ्यः। ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं मे पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुभद्रे च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। అతివ జౌవనమురాయలకు పెట్టని కోట అతివ జౌవనమురాయలకు పెట్టని కోట పతిమదన సుఖరాజ్య భారంబు నిలుప పతిమదన సుఖరాజ్య భారంబు నిలుప అతివ జౌవనమురాయలకు పెట్టని కోట పతిమదన సుఖరాజ్య భారంబు నిలుప పతిమదన సుఖరాజ్య భారంబు నిలుప. మనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప. పంకజానన రూపు బంగారులో నిక్కు వెంకటేశ్వరు సిరులు వెదజల్లగా పంకజానన రూపు బంగారులో.